नमस्कार, ज्योतिष की पाठशाला ऑनलाइन कक्षा में आप सभी का स्वागत है। आप सभी के सामने मैं डॉक्टर मनीष त्रिपाठी उपस्थित हुआ हूँ होरा स्कंद से लघु जातकम नामक ग्रंथ को लेकर के। और इस ग्रंथ का मैंने विचार किया है कि एक एक अधिकार को वाचन करके डाल दूंगा, ताकि जिसके पास भी पुस्तक नहीं होंगी वह कृपया सुन करके श्लोकों को याद करके जान सकता है। ठीक है, तो आइए वाचन के क्रम में शुरू करते हैं। यस्योदयास्तसमये सुरमुकुटनिघृष्टचरणकमलोऽपि कुरुतेऽञ्जलिं त्रिनेत्र स जयति धाम नाम निधिसूर्यः। ग्रंथारंभ का प्रयोजन। होराशास्त्रं वृत्तैर्मया निबद्धं निरीक्ष्य शास्त्राणि यत्यस्यापि आर्याभिसारमहं संप्रवक्ष्यामि। ग्रंथ की प्रशंसा। यदुपचितमन्यजन्मनि शुभाशुभं तस्य कर्मणः पंक्तिं व्यंजयति शास्त्रमेतत्तमसि द्रव्याणि दीपिव। काल पुरुष के अवयव। शीर्षमुख बाहु हृदयोदराणि कटिबस्ति गुह्य संज्ञानि उरुजानुजङ्घे चरणावितीराशयो अजाद्याः। कालनरस्य वयवान् पुरुषाणां चिन्तयेत् प्रसवकाले सदसद्ग्रह शनियोगात् पुष्टाशोपद्रवास्ते च। राशियों के वर्ण। अरुण सित हरित पाटल पाण्डु विचित्राः सितेतर्भिसङ्गौ पिंगल कर्बुर बभ्रुक मलिना रुचयो यथा संख्यम। मेष राशियों की पुरुषादि संज्ञा एवं दिशा। क्रूं स्त्री क्रूरार क्रूरौ चर स्थिर द्विस्वभाव संज्ञाश्च अजवृष मिथुन कुलीरा पंचम नवमैः शयेन्द्राद्याः। मेषादि राशियों नौ मांसों के स्वामी। कुज शुक्र गेन्द्वार्कज्ञ शुक्र कुज जीव शौर्यं गुरवः मेषा नवांसकानां मजमकर तुला कुलीराद्याः। होरा द्रेष्काण द्वादशांश के स्वामी। स्वगृहाद द्वादश भागा द्रेष्काणाः प्रथम पंचम नवपानानां। होरे विषमे अर्केन्दो समरासौ चंद्र तीक्ष्णांशोः। त्रिशांश के स्वामी। कुजयम जीवज्ञशिताः पंचेन्द्रिय वसुमुनीन्द्रियांशानां विषमेषु समक्षेषु उत्क्रमेण त्रिशांसपाः कल्प्याः। राशियों के दिशा बल और काल बल का ज्ञान। नृचतुष्पकीटाप्यबलिनः प्रागदक्षिणपरोत्तरगाः सन्ध्याद्विरात्रिबलिनः कीटानि चतुष्पदाश्चैवं। राशियों की द्विपदादि संज्ञा। मेष वृषधन्वी सिंहाश्चतुष्पदा मकर पूर्व भागश्च कीटः कर्कट राशि सरीसृपो वृश्चिकः कथितः। मकरस्य पश्चिमार्धं गेयो मीनश्च जलचराख्यातः मिथुन तुला घटकन्या द्विपदाख्या धन्वी पूर्वभागश्च। राशि बल का ज्ञान। अधिपयुतो दृष्टो वा बुधजीवेक्षितश्च चितस्य यो राशिः स भवति बलवान् यदा युक्तो दृष्टोऽपि वा शेषैः। तन्वादि द्वादश भाव। तनुधन सहज सुहित सुतरि पूजाया मृत्यु धर्म कर्माख्याः। व्ययिति लग्नाद् भावश्च चतुरस्राख्ये अष्टम चतुर्थे। चतुर्थ पंचम नवम भाव की संज्ञा क्या कह रहे हैं। पताल ही बुकवेश्म शुकबंधु संज्ञा चतुर्थ भावस्य नव पंचमे त्रिकोणे नवमर्चम त्रित्रिकोणम च। अन्य भाव की संज्ञा। धी पंचमं तृतीयं दुश्चिक्यं सप्तमं तु यामित्रं द्यूनं द्यूनं चतश्छिद्रं छिद्रम अष्टमं द्वादशम ऋष्पम। भाव के केंद्र फड़ परफर और आपोक्लीन संज्ञा। केंद्र चतुष्टय कंटक लग्नात् अष्टदशम चतुर्थानां संज्ञः परतः पड़फरम आपोक्लीनं च तत्परः। उपचय अनुपचय तथा वर्गोत्तम नवमांश। त्रिषडेकादशम अनुपचय भवनानामन्यतो अन्यथान्यानि वर्गोत्तमा नवांसा चरादिषु प्रथम मध्यान्त्याः। राशियों की दिन रात्रि बल एवं शीर्षोदय संज्ञा। मेषाद्याश्चत्वारः सधन्वी मकरा छपा बला गेया पृष्ठोदया विमिथुनाः शीर्षान्ये ह्युभयतो मीनः। ग्रहों का उच्च स्थान क्या है भैया? तो अजवृष मृगांगना करकी मीन वडिजाम वडिजामंसके स्विद्विना। केऽस्विना द्विजाः 10 20 विंशत्यष्टाविंशतितिथि इन्द्रिय त्रिनवविंशेषु अजविस्मिगाङ्गना गर्गी मीन वडिजा मंसकेष्विद्नाद्विच्छाः नाद्विच्छाः 10 शिख्यष्टाविंशतितिथि इंद्रिय त्रिनवविंशेषु। ग्रहों के नीच और त्रिकोण स्थान। उच्चानीचं सप्तमम् अर्कादीनां त्रिकोण संज्ञानि सिंहवृषा अजम प्रमदा कार्मुकं भृत्तौलिकुंभधराः। ग्रहों की षड्वर्ग संज्ञा। गृहोराद्रेशकाणा नवभागो द्वादशांशकत्रिंशः वर्गः प्रत्ययेतव्यो ग्रहस्य योर्यस्य निर्दिष्टः। इति दैवज्ञ वाराह मिहिर विरचित लघु जातकम राशि बलाध्याय प्रथमः। इस प्रकार से राशि बलाध्याय संपूर्ण हुआ। आप सभी के सामने वाचन क्रम में मैं अगला अध्याय लेकर के पुनः उपस्थित होऊंगा। तब तक के लिए नमस्कार।